राम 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 सुप्रभातं सर्वेषाम्। आदौ मङ्गलं कुर्मः। गुरुरेव गतिर्गुरुमेव भजे, गुरुनैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। सर्वेषां हार्दं स्वागतम्। आदौ कण्ठपाठाभ्यासं कुर्मः। ये वक्तुम् इच्छन्ति कृपया हस्तम् उत्तोलयन्तु। प्रेमा भगिनी। नमस्ते भगिनी। नमस्ते। अभिवाद्याथ सकलान् अमरान् पवनात्मजः, अभिवाद्याथ सकलान् अमरान् पवनात्मजः। अभिवाद्याथ सकलान् अमरान् पवनात्मजः। पुप्लुवे च गिरेस्तस्मात् विलङ्घयितुमर्णवम्, पुप्लुवे च गिरे तस्मात् विलङ्घयितुम् अर्णवम्। पुप्लुवे च गिरेस्तस्मात् विलङ्घयितुम् अर्णवम्। धन्यवादः। धन्यवादः भगिनी। विजय कुमार महोदय। नमस्ते भगिनी। नमस्ते। ससमुल्लङ्घ्य मैनाकं सुरसामभिवाद्य च, ससमुल्लङ्घमैनाकं सुरसामभिवाद्य च। ससमुल्लङ्घमैनाकं सुरसामभिवाद्य च। ससमुल्लङ्घ्य मैनाकं सुरसामभिवाद्य च। निहत्य सिंहिकां नीत्या पारं प्राप महोदधेः, निहत्य सिंहिकां नीत्या पारं प्राप महोदधे। निहत्य सिंहिकां नीत्या पारं प्राप महोदधे। धन्यवादः। महोदधेः। महोदधेः। सम्यक्, धन्यवादः महोदय। रञ्जिनी भगिनी। नमस्ते भगिनी। नमस्ते। लङ्काधिदेवतां जित्वा तां प्रविश्यानिलात्मजः, लङ्काधिदेवतां जित्वा तां प्रविश्यानिलात्मजः। लङ्काधिदेवतां जित्वा तां प्रविश्यानिलात्मजः। सीतां विचिन्वन्नद्राक्षीत् निद्राणन्निशिरावणम्, सीतां विचिन्वन्नद्राक्षीत् निद्राणं निशिरावणम्। सीतां विचिन्वन्नद्राक्षीत् निद्राणं निशिरावणम्। सम्यक्। तत्र धन्यवादः। विचिन्वन् नकारद्वयं सम्यक्, तत्र स्ट्रेस् इतोपि वन्न हा। द्राक्षीत्। धन्यवादः भगिनी। धन्यवादः। राम राम भगिनी। राम राम राम। अपश्यंस्तत्र वैदेहीं विचिन्वानस्ततस्ततः, अपश्यंस्तत वैदेहीं विचिन्वानस्ततस्ततः। अपश्यंस्तत्र वैदेहीं विचिन्वानस्ततस्ततः। अशोकवनिकां गत्वा सीतां खिन्नां ददर्श सः, अशोकवनिकां गत्वा सीतां खिन्नां ददर्श सः। अशोकवनिकां गत्वा सीतां खिन्नां ददर्श सः। धन्यवादः भगिनी। अमिता भगिनी, ललिता भगिनी। नमस्ते। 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 पादपङ्कञ्चिदारुह्य तत्पलाशैः सुसंवृतः, पादपं कञ्चिदारुह्य तत्पलाशैः सुसंवृतः। पादपं कञ्चिदारुह्य तत्पलाशैः सुसंवृतः।
आस्ते स्म मारुतिस्तत्र सीतेयमिति तर्कयन् आस्ते स्म मारुतिस्तत्र सीतेयमिति तर्कयन् आस्ते स्म मारुतिस्तत्र सीतेयमिति तर्कयन् धन्यवादः प्रकाश मोहिनी भगिनी नमस्ते नमस्ते रावणस्तु तदा भेत्य मैथिलीं मदनार्दितः तदाभ्येत्य मैथिलीं मदनार्दितः रावणस्तु तदाभ्येत्य मैथिलीं मदनार्दितः भार्याभवममेत्येवं बहुधा समयाचत भार्याभवममेत्येवं बहुधा समयाचत भार्याभवममेत्येवं बहुधा समयाचत धन्यवादः भगिनी धन्यवादः भगिनी हरीन् महोदय आं भगिनि नमस्ते नमस्ते। अहं त्वदनुगानस्याम् इत्येषा तन्निराकरोत् अहं त्वदनुगानस्याम् इत्येषा तं निराकरोत् अहं त्वदनुगानस्याम् इत्येषा तं निराकरोत् काममन्युपरीतात्मा रावणोऽथ गृहय्ययौ काममन्युपरीतात्मा रावणोऽथ गृहय्ययौ काममन्युपरीतात्मा रावणोऽथ गृहय्ययौ धन्यवादाः धन्यवादः भगिनि रविशंकर महोदय हरि ओम् आचार्य हरि ओम् गते तु रावणे सीतां प्रलपन्तीं समारुतिः गते तु रावणे सीतां प्रलपन्तीं समारुतिः गते तु रावणे सीतां प्रलपन्तीं समारुतिः प्रलपन्तीं दीर्घः प्रलपन्तीं समारुतिः उक्त्वा रामस्य वृत्तान्तं प्रददौ चाङ्गुलीयकम् उक्त्वा रामस्य वृत्तान्तं प्रददौ चाङ्गुलीयकम् उक्त्वा रामस्य वृत्तान्तं प्रददौ चाङ्गुलीयकम् धन्यवादः श्यामला भगिनी नमस्ते भगिनि नमस्ते तत्समादाय वैदेही विलप्य च भृशं पुनः तत्समाधाय वैदेही विलप्य स वृषं पुनः तत्समादाय वैदेही विलप्य च वृषं पुनः चूडामणिं ददौ तस्य करे सा मारुतेः प्रियम् चूडामणिं ददौ तस्य करे सा मारुतेः प्रियं चूडामणिं ददौ तस्य करे सा मारुतेः प्रियम् धन्यवादः भगिनी धन्यवादः नलिनी भगिनी नमस्ते भगिनी नमस्ते मा विषादं कृथा देवी राघवो रावणं रणे मा विषादं कृता देवी राघवो रावणं रणे मा विषादं कृता देवी राघवो रावणं रणे हत्वा त्वां नेष्यतीत्येनाम् आश्वास्य सविनिर्ययौ हत्वा त्वं नेष्यते येनाम् आश्वास्य स विनिर्ययौ हत्वा त्वां नेष्यते येनाम् आश्वास्य स विनिर्ययौ पुनः एकवारं पाठयामि हत्वा त्वां नेष्यतीत्येनाम् आश्वास्य सविनिर्ययौ हत्वा त्वां नेष्यत्येनाम् आश्वास्य
स विनिर्ययौ हत्वा त्वां नेष्यत्येनाम् आश्वास्य स विनिर्ययौ नेष्यतीत्येनाम् नेष्यत्येनाम् स्वभनि नेष्यति इत्येनाम् नेष्यतीत्येनाम् नेष्यतीत्येनाम् अस्तु वा अस्तु अभ्यासं करोतु भगिनि धन्यवादः धन्यवादः श्रीनिवासन महोदय राम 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 नीतिमान् सोऽपि सञ्चिन्त्य बभञ्जोपवनं च तत् नीतिमान् सोऽपि सञ्चिन्त्य भवञ्जोपवनञ्च तत् नीतिमान् सोऽपि सञ्चिन्त्य भवञ्जोपवनं च तत् अक्षादीनि च रक्षांसि बहूनि समरे वधीत् अक्षादीनि च रक्षांसि बहूनि समरेष्वदीत् अक्षादीनि च रक्षांसि बहूनि समरे वदीत् धन्यवादः महोदय धन्यवादः सुधा भगिनी नमस्ते भगिनी नमस्ते ततः शक्रजिता युद्धे बद्धः पवननन्दनः ततः शक्रजिता युद्धे बद्धः पवननन्दनः ततः शक्रजिता युद्धे बद्धः पवननन्दनः प्रतापं रघुनाथस्य रावणं तन्यवेदयत् प्रतापं रघुनाथस्य रावणं तन्यवेदयत् प्रतापं रघुनाथस्य रावणं तन्यवेदयत् धन्यवादः भगिनी धन्यवादः सीतारामन महोदय नमस्ते महोदय नमस्ते रक्षोदीपितलाङ्गूलः सतुलङ्कामशेषतः रक्षोदीपितलाङ्गूलः सतुलङ्कामशेषतः रक्षोदीपितलाङ्गूलः सतुलङ्कामशेषतः दग्ध्वा सागरमुत्तीर्य वानरान् समुपागमत् दग्ध्वा सागरमुत्तीर्य वानरान् समुपागमत् दग्ध्वा सागरमुत्तीर्य वानरान् समुपागमत् धन्यवादः महोदय धन्यवादः महोदय आदित्यन महोदय नमो नमः राम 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 स गत्वा वानरैः साकं राघवायात्मना कृतम् स गत्वा वानरैः साकं राघवायात्मना कृतम् स गत्वा वानरैः साकं राघवायात्मना कृतम् निवेदयित्वा सकलं ददौ चूडामणिं च तत्तम् निवेदयित्वा सकलं ददौ चूडामणिं शतम् निवेदयित्वा सकलं ददै चूडामणिं शतम् धन्योऽस्मि धन्यवादः इदानीं प्रयोगाः तत्र पूर्वम् अस्माभिः कर्तरि कर्मणि प्रयोगविषये ज्ञातं गतवर्गे भावे प्रयोगः कथं भवति इति ज्ञातः इदानीम् अद्य तत्र आदौ किञ्चित् अभ्यासं कुर्मः अत्र वाक्यानि सन्ति तत्र एकवचने द्विवचने बहुवचने एवं तत्र वाक्यानि सन्ति एतेषां वाक्यानां प्रयोगपरिवर्तनं करणीयम् आदौ हेमा भगिनी आदिमवाक्यत्रयस्य प्रयोगपरिवर्तनं प्रथमं कर्तरि प्रयोगे यद् वाक्यमस्ति तत् पठतु अनन्तरं कर्मणि आम् राम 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 बालकः श्लोकं पठति बालकेन श्लोकं पठ्यते नियमः कः कर्मपदस्य कर्मणि प्रयोगे कर्मपदस्य कर्मणि प्रयोगे कर्मपदं
कर्मपदम is in Which vibhakti? प्रथमा विभक्ति. Then श्लोकः Hmm. श्लोकः पठ्यते. पुनः एकवारं बालकः sorry पुनः एकवारं बालकः प्रथमवाक्यस्य बालकः श्लोकं पठति. बालकेन श्लोकः पठ्यते. सम्यक् बालकः श्लोकौ पठति. बालकेन श्लोकौ पठ्यते. श्लोकौ बालकः द्विवचनं श्लोकौ इति isn't it? श्लोकौ सम्यक् द क्रियापद पठ्यते पठ्येते. सम्यक् बालकः श्लोकान् पठति. बालकेन श्लोकान् पठ्यन्ति. श्लोकाः पठ्यन्ते. श्लोकाः पठ्यन्ते. सम्यक् धन्यवादः भगिनी. धन्यवादः. So if we observe here, so all the three in the all three sentences the karta is balakaha in singular form and the kriyapada is follows kartrupada in kartari prayoga. So it is everywhere it is pathati only, balakaha pathati, but the karmapada is changing in ekavachana, dvivachana, bahuvachana. In the same way other 6 sentences also. So next 3 sentences are in dvivachana, the karta is in dvivachana, and next 3 the karta is in bahuvachana. Tadadharena the kriyapada is changing here, pathatah pathanti. Evam tatra vakyatrayam patitva tasya karmani प्रयोगपरिवर्तनं कुर्मः. नेक्स्ट दिविजा भगिनी. बालकौ श्लोकं पठतः. बालकौ श्लोकः पठ्यते. कर्मणि नियमः बालकाभ्यां श्लोकः पठ्यते. सम्यक्. बालकौ श्लोकौ पठतः. बालकाभ्यां श्लोकौ पठ्येते. बालकौ श्लोकान् पठतः. बालकाभ्यां श्लोकाः पठ्यन्ते. सम्यक् धन्यवादः. धन्यवादाः. प्रेमा भगिनी. बालकाः श्लोकं पठन्ति. बालकैः श्लोकः पठ्यते. बालकाः श्लोकौ पठन्ति. बालकैः श्लोकौ पठ्येते. बालकाः श्लोकान् पठन्ति. बालकैः श्लोकाः पठ्यन्ते. सम्यक् धन्यवादः भगिनी. एवं तत्र अत्र बालकः इति उदाहरणं दर्शितम्. अन्यत्र नामपदमपि स्यात्. कस्यचित् नाम भवेत् अथवा किं कर्मपदं भिन्नं स्यात्. श्लोकः इत्यस्मिन् स्थाने स्त्रीलिङ्गे स्त्रीलिङ्गशब्दम् उपयुज्य भवन्तः प्रयोगपरिवर्तनं कर्तुं शक्नुवन्ति. क्रियापदमपि एवमेव परिवर्त्य अभ्यासं कुर्मः. एवम् अग्रे इदानीं बालकः प्रथमा विभक्तौ अस्माभिः कथं परिवर्तनं भवति इति ज्ञातम्. इदानीं तत्र मध्यमपुरुषे कथं भवति इति पश्यामः. तत्र किं नियमम् एकवारं स्मरन्तु. अस्मदिष्मद् भवति चेत् प्रयोगस्य कर्मणि क्रियापदस्य परिवर्तनं भवति वा नास्ति वा इति एकवारं प्रयोगं स्मरन्तु. नियमं स्मरन्तु. नियमं स्मृत्वा किं वाक्यपरिवर्तनं कुर्मः. सीतारामन् महोदय. नमस्ते महोदय. त्वं श्लोकं पठसि. त्वया श्लोकः पठ्यते. सम्यक्. त्वं श्लोकौ पठसि. त्वया श्लोकौ पठ्येते. त्वं श्लोकान् पठसि. त्वया श्लोकाः पठ्यन्ते. पठ्यन्ते. सम्यक् धन्यवादः महोदय. धन्यवादः महोदय. रञ्जिनी भगिनी.
युवां श्लोकं पठतः युवाभ्यां श्लोकः पठ्यते. Then युवां श्लोकौ पठतः युवाभ्यां श्लोकौ पठ्येते. युवां श्लोकान् पठतः युवाभ्यां श्लोकाः पठ्यन्ते. सम्यक्. धन्यवादः भगिनी. धन्यवादः. अग्रे अमिता भगिनी. यूयं श्लोकं पठत युष्मभिः श्लोकः पठ्यते. यूयं श्लोकौ पठत युष्मभिः श्लोकौ पठ्येते. यूयं श्लोकान् पठत युष्मभिः श्लोकाः पठ्यन्ते. सम्यक्. धन्यवादः भगिनी. धन्यवादः. रविशंकर महोदय. हरि ओम्. हरि ओम्. अहं श्लोकं पठामि. मया श्लोकः पठ्यते. सम्यक्. अहं श्लोकौ पठामि. मया श्लोकौ पठ्येते. अहं श्लोकान् पठामि. मया श्लोकाः पठ्यन्ते. सम्यक्. धन्यवादः महोदय. अन्येषाम् अवकाशः. पद्मावती भगिनी. नमस्ते भगिनी. नमस्ते. आवां श्लोकं पठावः. आवाभ्यां श्लोकः पठ्यते. आवां श्लोकं पठावः. आवाभ्यां श्लोकौ पठ्येते. आवां श्लोकान् पठावः. आवाभ्यां श्लोकाः पठ्यन्ते. सम्यक्. धन्यवादः भगिनी. धन्यवादः. सतीश महोदय. वयं श्लोकं पठामः. अस्माभिः श्लोकः पठ्यते. सम्यक्. वयं श्लोकौ पठामः. अस्माभिः श्लोकौ पठ्येते. न दृश्यते भगिनी. वयं श्लोकान् पठामः. अस्माभिः श्लोकाः पठ्यन्ते. सम्यक्. धन्यवादः महोदय. धन्यवादः. एवं तत्र त्रिषु वचनेषु पुरुषेषु च कथं तत्र वाक्यानि भवन्ति, तेषां परिवर्तनं कथमिति अस्माभिः ज्ञातानि. एवं वी कैन ट्राई फॉर अदर कर्तृपदा कर्मपदा एंड क्रियापदा. वी कैन प्रैक्टिस दैट. अग्रे किं तत्र तवतु इति अस्माभिः ज्ञातं. तत्र आदौ अत्र पठ धातुमेव स्वीकुर्मः. मया तत्र तवतु प्रत्ययस्य यद् रूपम् अस्ति तदत्र न दर्शितं. भवद्भिः वक्तव्यम् आदौ. जयराम महोदय. युवकः श्लोकं पठति. So पठति, the tavatu form is गच्छति गतवान्. पठति युवकः श्लोकं पठवान्. पठवान् वा पठितवान् वा? पठितवान्. युवकः श्लोकं पठितवान्. Okay. First you can tell all the tavatu forms. युवती श्लोको पठितवती. युवती श्लोकौ पठितवती. सम्यक्. मित्रं श्लोकान् पठितवत्. सम्यक्.
युवकौ श्लोकं पठितौ युवकः युवकौ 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 श्लोकं पठितवन्तः पठितवान् पठितवन्तौ पठितवन्तौ हा धन्यवादः पठितवन्ती स्त्रीलिंग पठितवन्ती वत्यौ पठितवत्यौ See the sentence again. युवत्यौ श्लोकौ पठितवत्यौ वन्तौ वन्तौ मित्रे श्लोकान् पठितवती पठितवती अस्तु धन्यवादः धन्यवादः PS कृष्णन् महोदय युवकाः स्लोगन् पठितवन्तः सम्यक् युवत्यः श्लोकौ पठितवत्यः next I am not able to see it madam मित्राणि श्लोकान् मित्राणि श्लोकान् पठितवन्ति पठितवन्ति सम्यक् धन्यवादः महोदय thank you सो अत्र किम् अवलोकनीयम् अस्माभिः तत्र एकवचने द्विवचने बहुवचने कथं तत्र तवतु प्रत्ययः परिवर्तितः भवति इति पठितवान् पठितवन्तौ पठितवन्तः पठितवती पठितवत्यौ पठितवत्यः पठितवत् मित्रमिति नपुंसकलिङ्गे अस्ति अतः पठितवत् पठितवती अत्र द्विवचने दीर्घः भवति पठितवती पठितवन्ति अत्र किं भवति पठितवन्ति इति अस्ति तत्र ह्रस्वः भवति नपुंसकरूपाणि किञ्चित् अस्माभिः पूर्वं न दृष्टानि स्युः इदानीं पठितवत् पठितवती पठितवन्ति इति एवं नपुंसकलिङ्गरूपाणि भवन्ति इदानीं तवतु प्रत्यये अस्माभिः वाक्यानि प्राप्तानि now we have to convert these sentences into karmani then what we have to use if the sentences are in tavatu pratyaya if the kriya pada is in tavatu form then we have to change into the form so based on the linga and vachana of karma pada so prakash mohini bagini युवकः श्लोकं पठितवान् युवकेन श्लोकः पठितः युवकेन श्लोकः पठितः सम्यक् युवती श्लोकौ पठितवती युवत्या श्लोकौ पठितौ सम्यक् मित्रं श्लोकान् पठितवत् मित्रेण श्लोकाः पठिताः सम्यक् धन्यवादः भगिनी नलिनी भगिनी yes ma'am युवकौ श्लोकं पठितवन्तौ युवकाभ्यां श्लोकः पठितः श्लोकः नो श्लोकः sorry पठितः युवत्यौ श्लोकौ पठितवत्यौ युवकाभ्यां युवती इति अस्ति युवत्यौ ओ युवत्यौ वा सो युवतीभ्यां श्लोकौ पठितौ भगिनि पठितौ मित्रे श्लोकान् पठितवती मित्राभ्यां
श्लोकाः पठितवती पठिताः पठिताः सम्यक् धन्यवादः भगिनी पद्मावती भगिनी युवकाः श्लोकं पठितवन्तः युवकैः श्लोकः पठितः युवत्यः श्लोकौ पठितवत्यः युवतीभिः श्लोकौ पठितौ मित्राणि श्लोकान् पठितवन्ति मित्रैः श्लोकाः पठिताः सम्यक् धन्यवादः भगिनी सो अत्र किम् अस्ति पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे च कर्तृपदानि सन्ति तदनुगुणम् अत्र कर्मणि किं भवति परिवर्तनं कुर्मः अनन्तरं कर्मपदं पुनः क्रियापदस्य परिवर्तनं भवति अत्र किम् अस्ति आदौ तत्र केवलं शब्दाः अत्र निर्दिष्टाः सर्पः मूषकः खाद् इति धातुः तत्र किं करणीयम् आदौ किं तव तु वाक्यं वदन्तु अनन्तरं कर्मणि परिवर्तनं कुर्मः हरीन् महोदय आं भगिनि सर्पः मूषकं खादितवान् सर्पेण मूषकः खादितः सम्यक् अस्तु प्रथमम् इदं दर्शयामि नेक्स्ट् वन् अहमेव आम् गृहिणी पाकं कृतवान् गृहिणी पाकं कृतवान् कृतवान् वा कृतवती हाँ, सत्यं गृहिणी पाकं कृतवती गृहिण्या पाकः कृतः सम्यक् वैद्यः औषधं दत्तवान् वैद्येन औषधं दत्तः दत्तम् औषधं सत्यं दत्तं सत्यं हाँ। अहमपि वा आम् अस्तु शिशुः क्षीरं पीतवान् शिशुना क्षीरं पीतम् अस्तु धन्यवादः महोदय पीतवान् सत्यं धन्यवादः धन्यवादः भगिनि सीतारामन् महोदय कृष्णमूर्ति यात्रिकः सङ्केतः स्मृतवान् यात्रिकः सङ्केतः वा प्रथमा वा द्वितीया विभक्तिः वा कर्मपदं सङ्केतः अस्ति सङ्केतः इति केवलं तत्र शब्दः वर्तते तस्य परिवर्तनं सोरि यात्रिकः सङ्केतं स्मृतवान् यात्रिकेन सङ्केतः स्मृतः सम्यक् देवः भक्तान् रक्षति देवेन भक्ताः रक्षिताः सम्यक् धनिकः माला नयति धनिकः मालां नयति धनिकेन माला नीता शिष्यः गुरुं वन्दते शिष्येण गुरुः वन्दितः सम्यक् महोदय धन्यवादाः महोदय तत्र पुनः अन्तिमवाक्यं तव तु प्रत्यये कथं भवति शिष्यः गुरुं वन्दितवान् सम्यक् धन्यवादः एवं तत्र इदानीं यदि धातुः दत्तः चेदपि कथं परिवर्तनं करणीयम् इति अस्माभिः ज्ञातव्यम् एवं तत्र किम् अस्ति लिङ्गं यथा परिवर्तितं भवति तथा क्रियापदस्य अपि लिङ्गपरिवर्तनं भवति मूषकः पुल्लिङ्गे अस्ति सो खादितः औषधम् इस् इन् नपुंसकलिङ्ग सो दत्तं भक्ताः so it is pullinga and in bahuvachana so the kriya pada is also in
Bahuvachana. Mala, it is Strilinga and in Ekavachana. So, Nita, Strilinga, Ekavachana form. So, in Karmani, Yada, Ta and Tavatu, Pratyayoho Upayogah kriyate, Tadanim, Evam, Tatra, Linga Bhedaha, Vachana Bhedaha api Bhavati iti, Vayam Jnatavantaha. Idanim Kim Karaniyam, Etavatparyantam asmabhihi, Tavatu प्रत्ययतः कर्तरितः कर्मणि एवं परिवर्तनं कृतम्. इदानीं कर्मणि वाक्यानि भवन्ति, तस्य कर्तरि प्रयोगे तेषां वाक्यानां परिवर्तनं करणीयं. नलिनी सम्पत् भगिनी. वृद्धेन यानं दृष्टं. वृद्धः यानं दृष्टवान्. सम्यक्. गायिकाभिः गीते श्राविते. गायिकाः गीतं श्रावितवन्तः. गीते इति अस्ति. गीते वा? ओके. श्रावितवन्तौ अस्तु वा? पुनः सम्यक् करोतु. गायिकाभिः गायिकाः गीते श्रावितवन्तः. ग्राहितवत्यः. किमर्थं वत्यः? गायिका स्त्रीलिंग बहुवचन. स्त्रीलिंग बहुवचन. सम्यक्. अस्माभिः घटना ज्ञाता. अस्माभिः युष्मद् सप्तम न. वयं घटना ज्ञाता. वयं घटना ज्ञास्या. How it will come? ज्ञास्यामः. No. ज्ञातः ज्ञातवान्. ज्ञातवान्. Vayam, it can be asmabhihi. You can take it as strilinga or pullinga, anything. Okay. Vayam ghadana. What is that? ज्ञातवत्यः. ज्ञातवत्यः. अत्र घटना इति अस्ति. घटनाम् इति भवेत्. Yes. We have to change घटनाः. We have to make it. Okay. बालैः पाठाः पठिताः. बालाः पाठाः पठितवन्तः. अस्तु वा? बालाः पाठाः वा? रामं पाठान्. अस्तु, I forgot that. बालाः पाठान् पठितवन्तः. सम्यक्. धन्यवादः. गुरुणा. अस्तु, धन्यवादः. तर्हि अत्र कथं परिवर्तनं जायमानमस्ति इति ज्ञायमानमस्ति इति चिन्तयामि. यदि तत्र क्लेशः अस्ति चेत् यू कैन आस्क. पद्मावती अस्ति भगिनी. गुरुणा नियमाः सूचिताः. गुरुः नियमान् गुरुः सूचितवान्. अधिकारिणा सञ्चिके परिशीलते. अधिकारिणी शब्दं. So अधिकारी संचिका means file. द्वितीया विभक्ति. So संचिके same. only. Yes. Okay. संचिके. So अधिकारी संचिके परिशीलितवान्. सम्यक्. रजकेन वस्त्राणि शालितानि. रजकः वस्त्राणि शालितवान्. बालाभ्यां फलरसः पीतः. बालौ फलरसं पीतौ. तवतु. सारी पीतः पीतवन्तौ. बालौ फलरसं पीतवन्तौ. धन्यवादः भगिनी. धन्यवादः.
So one small correction in asmabhihi ghatana jnata. So vayam ghatanam jnatavantaha ityapi shakyate. So if you want to change all the kartrukarma kriyapada in plural, we can use vayam ghatanaha jnatavantaha ityapi bhavati. Atra ghatana ityeva परिवर्तयामि. वयं घटनां ज्ञातवन्तः इति भवतु. इदानीं तत्र लङ्लकारे कथं तत्र प्रयोगपरिवर्तनम् इति गतपर्याये पृष्टं. तत्र आदौ वयं कर्तरि पुनः कर्मणि रूपाणि कथं भवन्ति इति ज्ञास्यामः. तत्र केचन धातवः अत्र निर्दिष्टाः. तेषां एकवचनं बहुवचनरूपम् अत्र स्वीकृतमस्ति. पठति इत्यस्य लट्लकाररूपं, तस्य लङ्लकारे रूपं किं भवति? अपठत्, अपठन् इति बहुवचने. अपठत्, अपठताम्, अपठन्. एवम् अत्र निर्दिष्टानां धातूनाम् अथवा क्रियारूपाणां तत्र एकवचनरूपं बहुवचनरूपं लङ्लकारे वयं वदामः. Those who have not got the chance, please raise your hand. Divija Bhagini. लिखति, अलिखत्, अलिखन्. गच्छति, अगच्छत्, अगच्छन्. धावति, अधावत्, अधावन्. ताडयति, अताडयत्, अताडयन्. भक्षयति, अभक्षयत्, अभक्षयन्. स्थापयति, अस्थापयत्, अस्थापयन्. क्षालयति, अक्षालयत्, अक्षालयन्. पिबति, अपिबत्, अपिबन्. सम्यक्, धन्यवादः. धन्यवादः. In the same way, we have to identify the Langlakara forms. Amita Bhagini. जानाति, अजानत्, अजानात्, अजानात्, अजानन्. करोति, अकरोत्, अकुर्वन्. ददाति, अददात्, अददात्, अदतात्, अददन्. अददुहु, अददुहु, अददुहु. वन्दते, आवन्दन्, आवन्दत्, आवन्दत, आवन्दत, आवन्दे, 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 अवन्दन्त. अवन्दन्, अवन्दन्. किमर्थम्? अत्र आत्मनेपदधातुः अयं वन्दते इति. सो अवन्दत, अवन्दन्त. अवन्दन्त. कंपते, आकम्पन्त, आकम्पन्तन्. अकम्पत, आकम्पन्त, आकम्पतन्त्. अकम्पत, अकम्पन्त. कंपन्त. सेवते, आसेवत, आसेवन्त. याचते, अयाचत, अयाचतन्. अयाचन्त. याचन्त. वर्धत, वर्धन्त. अवर्धत, अवर्धन्त. सहते, असहत, असहतन्त. असहन्त. असहन्त, असहन्त. अस्तु, धन्यवादः भगिनी. असहन्त. धन्यवादः. धन्यवादः.
एवम् अभ्यासं यदा कुर्मः, then we can easily without when we learn the forms, particularly for pat dhatu, if we learn all the lakaras, we can identify other same in the same gana, whatever the dhatus are there. According to that, we can identify the forms. And if we learn the Atmanepada dhatu, then we can identify the other Atmanepada dhatu forms. Why I have not given the Dvivachana here means, first, usually the Dvivachana usage is too less in our daily routine. So I have not taken, but we can, anyway, we are learning all the dhatu forms. There you will get to know the Dvivachana form. Idanim atra kim karaniyam iti chet. So first I will show what we have to do here means. Now we got to know the lang lakara forms for Parasmaipada and Atmanepada dhatu. Here in the Bhutakala lang lakara, so the Kriyapada is given. First we have to identify the Kartari lang lakara form and we have to change into Karmani, and after that Karmani in Bhutakala. 1 minute. Prathamam idanim Kartaryam langlakara rupani drishtani asmabhihi. Karmani katham langlakara rupani bhavanti iti pashyamaha. Tatra pathati ityasya apathat iti किम लंग्लकार रूपम अस्माभिः प्राप्तम्. इदानीम् अपठत् इति कर्तरि लंग्लकार रूपम् अस्ति. We have to change the apathat into कर्मणि लंग्लकार form. So कर्मणि लंग्लकारः कथं भवति? अपठ्यत, अपठ्यन्त. Before that, I just want to show you the ashtadhyayi.com, how it works in how you can get to know the forms through Ashtadhyayi. Hope you can see the screen. If yes, anyone can put a message here. Divija Bhagini, can you see the screen? Am Bhagini. Okay, Dhanyavadaha. So, let us take Bhudhatu. So, here the drop down is there. In the Kartari form, in all Lakara, we will get all the Rupas here. So, here Abhavat is the Lang Lakara form. So, this is in Kartari. If we click on the arrow mark drop down, we have the second option called Bhava Karmanoho. If we click on that, then we get the Karmani forms. Karmani forms here. So, if we observe the Lang Lakara form, Abhuyata. So, Bhavati ityasya bhuyate iti latlakara rupam. Abhavat iti langlakarasya abhuyata. Abhuyata, abhuyetam, abhuyanta. Abhuyathaha, abhuyetam, abhuyatvam. Evam tatra rupani bhavanti. Tatra abhuyata, abhavat ityasya abhuyata. Abhavat, abhavatam, abhuyetam, abhavan, abhuyanta. इति तत्र एवं रूपाणां परिवर्तनं भवति. तदाधारेण वयम् इदानीम् अत्र कथं रूपाणि परिवर्तितानि भवन्ति इति पश्यामः. सो फर्स्ट वी हैव अपठत्, पठ धातु, अपठ्यत, अपठ्यन्त. नेक्स्ट अलिखत्, अलिख्यत, अलिख्यन्त. अगच्छत्, गच्छति इत्यस्य गम्यते इति भवति. सो अगम्यत, अगम्यन्त. धावति, धाव्यते इति भवति. अधावत् अस्ति चेत् अधाव्यत, अधाव्यन्त. अताडयत्, अताड्यत, अताड्यन्त. अभक्षयत्, अभक्ष्यत, अभक्ष्यत,
अभक्ष्यन्त अस्थापयत् अस्थाप्यत अस्थाप्यन्त अक्षालयत् अक्षाल्यत अक्षाल्यन्त अपिबत् अपिब्यत पीयते क्षम्यताम् अपीयत अपीयन्त अपिब्यत इति न भवति पाधातोः पिबति इत्यस्य पीयते इति भवति सो अपिबत् इति कर्तरि लङ्लकार फॉर्म इन कर्मणि अपीयत अपीयन्त इति रूपाणि भवन्ति एवं अजानात् एतेषां परिवर्तनं केऽपि कर्तुम् इच्छन्ति चेत् हस्तम् उत्तोलयन्तु अमिता भगिनी अजानात् अजायन्त अज्ञायत अज्ञायत अज्ञायन्त सम्यक् अकरोत् अकुर्यत् अक्रियत अक्रियत अक्रियन्त अक्रियन्त अददात् अदद्यत अदद्यत अदद्यन्त ददाति इत्यस्य किं भवति दीयते इति भवति सो अददात् अदीयत अदीयत अदीयन्त सम्यक् अवन्द्यत अवन्द्यन्त अवन्दत अवन्द्यत अवन्द्यन्त सम्यक् अकम्पत अकम्प्यत अकम्प्यन्त असेवत असेव्यत असेव्यन्त अयाचत अयाच्यत अयाच्यन्त अवर्धत अवर्ध्यत अवर्ध्यन्त वृद्ध धातोः किं भवति अवृद्ध अवृद्ध अवृध्यत अवृध्यन्त असहत असह्यत असह्यन्त सम्यक् धन्यवादः भगिनी धन्यवादः एवं तत्र कर्मणि रूपाणि लङ्लकार रूपाणि कथं भवन्ति इति ज्ञातानि नौ just applying the same thing so here we will take the only ekavachana form so first we will change the khadati latlakara form into langlakara akhadat after that lati the khadati in karmani khadyate and akhadat tasya langlakara roopam akhadyata evam परिवर्तनं कुर्मः प्रकाश मोहिनी भगिनी पृच्छति अपृष्टत् पृच्छ्यते अपृच्छ्यत् अपृच्छ्यत अपृच्छ्यत शृणोति अशृणत् शृणुयते श्रूयते it will be श्रूयते or शृणुयते अश्रूयत in कर्मणि अश्रूयते अश्रूयते ददाति अदत्त अददात् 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 दीयते अदीयत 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 जानाति अजानात् जानयते न ज्ञाधातुः ज्ञायते ज्ञायते अज्ञायते अज्ञायते इति भवति वा अज्ञायत्
अज्ञायत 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 हम्म, स्पृशति अस्पृशत स्पृश्यते अस्पृश्यत हम्म, आह्वयति आव्यति आव्यत आव्यते आहव्यत So here, good try Bhagini for the last one. So ahvayati here, who is the dhatu? Who is the dhatu? So what happens means hooyate iti tatra karmani bhavati. So ahvayat, ahuyate, ahuyata. एवं तत्र रूपाणि भवन्ति. सतीश महोदय. स्मरति स्मर्यते अस्मरत् अस्मरत् भूते अस्मरत् भूते कर्मणि अस्मरन्त अस्मर्यत अस्मर्यत ध्यायति अद्य कर्तरि भूते ध्यायति अध्यायत् कर्मणि भूते कर्मणि वर्तमाने ध्यायति ध्यायते कर्मणि भूते अध्यायत सम्यक् पोषयति पोषयते कर्मणि वर्तमाने कर्तरि भूते पोषयति अपोषयत् कर्मणि भूते पोषयते अपोषयत अपोष्यत अपोष्यत पोष्यते जिघ्राति जिघ्राति कर्तरि भूते अजिघ्रत् कर्मणि वर्तमाने कर्मणि भूते अजिघ्रियत कर्मणि वर्तमाने कर्मणि जिघ्राति जिघ्रियते. So the dhatu is ghra dhatu. जिघ्रति इति तत्र क्रियापदं लट्लकारे अजिघ्रत् लङ्लकारे घ्रा धातुः इति कारणतः कर्मणि घ्रायते अघ्रायत क्रीणाति क्रीणाति अक्रीणत् कर्मणि क्रीडातु क्रयते अक्रयत क्री धातुः अतः क्रियते इति भवति दीर्घ क्रियते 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 कर्मणि वर्तमाने कर्तरि भूते कर्मणि भूते अक्रियत कर्तरि भूते अक्रीणात् अक्रीणात् लभते and वन्दते both are आत्मनेपद धातु, so I have given a there. लभते कर्तरि भूते अलभ्यत अलभत अलभत सम्यक् अलभत लभ्यते लभते लभ्यते कर्मणि भूते अलभ्यत सम्यक् वन्दते वन्द्यते कर्मणि वर्तमाने अवन्दत कर्तरि भूते अवन्द्यत कर्मणि भूते अवन्द्यत कर्मणि भूते सम्यक् धन्यवादः महोदय. धन्यवादः. So let us observe the krinati. So karoti and krinati, the hrasva and dirgha difference we have to observe here.
क्रीणाति इति कर्तरि लट्लकार form. So akrinat is the bhutakala langlakara form. So when we change into karmani in latlakara, it will become kriyate dirgha. For kru dhatu karoti, it will become hrasva kriyate. For krinati, dirgha will be happening here, kriyate. So akriyata. अतः भ्रमः मास्तु. यत्र कुत्रापि वाक्ये क्रियते इति दीर्घः अस्ति चेत् तत्र क्रीणाति क्री धातुः, यत्र ह्रस्वः अस्ति तत्र कृ धातुः. इदमेकं स्मरामः. इदानीं वाक्येषु कथम् इति पश्यामः. पुत्रः जलम् अपिबत् इति अस्ति. किं करणीयम्? अपिबत् इति यदस्ति तस्य परिवर्तनं करणीयं. कस्मिन् लकारे? कर्मणि लङ् लकारे परिवर्तनं करणीयं. पुनः अन्यनियमाः सामान्याः एव. कर्तृपदं तृतीयायां, कर्मपदं प्रथमाविभक्तौ, क्रियापदं कर्मपदम् अनुसरति इति नियमः अनुवर्तते. Only the change in कर्तरि prayoga, the kriyapada is in lang lakara, then in karmani lang lakara form only we have to use. Next, प्राचार्यः लेखनीम् अपातयत्. पातयति इति तत्र निजन्ते, अपातयत् इति लङ्लकार फॉर्म. प्राचार्येण लेखनी अपात्यत. नेक्स्ट, निर्वाहकः यातापत्रम् अयच्छत्. यातापत्रम् मीन्स टिकेट. निर्वाहकः कंडक्टर. Conductor has given the ticket. निर्वाहकः यातापत्रम् अयच्छत्. निर्वाहकेन यातापत्रम् अदीयत. तत्र ददाति यच्छति उभयोः अपि द लङ्लकार फॉर्म्स आर सिमिलर. छात्राः पाठम् अपठन्. छात्रैः पाठः अपठ्यत. नेक्स्ट, भगिनी बालान् अपश्यत्. भगिन्या बालाः अदृश्यन्त. So for दृश्य is the धातु. दृश्यते is कर्मणि लट्लकार form. अदृश्यत is कर्मणि लङ्लकार form. So why here अदृश्यन्त is बहुवचन means because बालाः is कर्मपदा here, that's why अदृश्यन्त is in बहुवचन. जनाः द्विचक्रिकाः अक्रीणन्. जनैः द्विचक्रिकाः अक्रीयन्त. अर्चकः श्लोकौ अशृणोत्. अर्चकेन श्लोकौ अश्रूयेताम्. उद्यानपालकः वृक्षान् अपालयत्. उद्यानपालकेन वृक्षाः अपाल्यन्त. एवं तत्र वाक्यानां परिवर्तनं वयं कुर्मः. तत्र प्रश्नाः सन्ति चेत् I will lower all your hands. If you have questions, you can ask. तत्र वर्धते इत्यस्य धातुः वृद्ध इति धातुः. So वर्धते वृद्ध्यते is in कर्मणि लट्लकार. अवर्धत अवृद्ध्यत इति भवति. तत्र रविशंकर महोदय, फर्स्ट वन is the correct answer. So the अयच्छत् अदीयत already informed. So दा धातोः एव यच्छ इति आदेशः भवति. तदानीं यच्छति इति भवति. सो अदीयत इति कर्मणि रूपाणि भवन्ति. यस, ललिता भगिनी. ललिता भगिनी, कैन यू हियर मी? ललिता, यस भगिनी. Hello, yeah. Provacha is
that changes into how the karmani prayoga. Okay. So pra here pra plus uvacha. धातुः कः आदौ? Uvacha. धातुः Vacha means vach dhatu. वाच धातु इति भवति वा? I don't know. I didn't understand. Confusion is. अस्तु, तत्र वस्तुतः ब्रूयि व्यक्तायां वाचि इत्येव धातुः. Let me share. उवाच इति तत्र लङ्लकाररूपमपि न किं लट्लकाररूपमपि न. So if you see here, aha, ahatuhu, ahuhu, this is the latlakara form, and in this is dvikarmaka dhatu, ubhayapadi. So atmanepadi, brute, bruvate, bruvate. This is the forms. But uvacha is litlakara. Okay. Then we have to choose in karmani the litlakara form only. Uche. Okay. प्रोवाचा किं भवति तदानीं? प्र प्लस ऊचे प्रोचे. हाँ, एवं तत्र यदा यत्र कुत्रापि सन्देहः अस्ति चेत् एवं वयं द्रष्टुं शक्नुमः. Thank you. Another one. Can I ask? Yes. Yeah. Na khalu ek chakro ratho gacchati. That khalu eka chakrena ratho means rathena gamyate na. एकचक्रः रथः इत्येव तत्र रथस्य एव एकचक्रः इति विशेषणं. सो एकचक्रेण रथेन एकचक्र रथो न गम्यते. एकचक्रेण रथेन न गम्यते. Ekena chakra is not correct. No, ekachakra is the already it is a samastapada, so we can change. One word and rathena gamyate. Okay, I got clear. That's thank you so much. धन्यवादः. नलिनी भगिनी. Begini, will you give some exercises on this, Begini, so that we'll get used to this? So in this class we have done the exercises only, Bhagini. No, further we want to see whether we are doing it correctly. If you can, we'll please. check, Bhagini. Okay, yes, धन्यवाद. okay. Next, Satish Mahodaya. Sorry, Adityan Mahodaya. Adiyan, Hari Om. I have no questions really. I have clarified. Okay. धन्यवादः. Satish Mahodaya. मम नाम द्वारकनाथ रेड्डी भगिनी. नमस्कारः. सुरसरस्वती सभा पुस्तकानि साफ्ट कॉपीज कुत्र कथं आप्नोमि कथं प्राप्तुं? I think in the group somebody has sent the PDF, I think, Mahodaya. If you can, if anyone can share. How to कथं group मध्ये प्रवेशनीयं समूह मध्ये? The link is already in the website, Mahodaya, in the course page. धन्यवादः भगिनी. अस्तु, धन्यवादः. Last question, Harin Mahodaya. Namaste, Bhagini. So, da dhatu, there are two, right? One is dana dane dhatu, bhavadigana, and one is dudai juhotyadigana. I'm always confused. Which one, the ayachat, adiyat, ayachat to adiyat comes under which one, and how would I, even though the meanings are same, the formations are different. So how would we know that? कदाचित् अभ्यासेन एव ज्ञायते, महोदय. So सामान्यतया the h, wherever the h is what it is becoming adesha, then yachati yachatah yachanti.
the rupas will be like that. But somewhere the forms are same as da dhatu only. Satyam, yeah. That is why, you know, it is very hard to figure out which they are using in which context. Okay. Is there a other than they are into separate gana, is there any difference between them? We need to further studies only we get to know that more. For this level, it is not required, I think. Okay, अस्तु, धन्यवाद भगिनी. अस्तु, धन्यवादः. सो तत्र ऋदुधातोः अन्तिमः प्रश्नः Q&A मध्ये अस्ति. ऋदु इति धातुः रोदिति इति कर्तरी रूपं भवति. So in कर्तरी लङ्लकार form will be arodat, arodit iti रूपद्वयं भवति. So when we change the same into karmani, roditi will be becoming rudyate. Rudu is the dhatu. So yate, rudyate. And the arodit iti langlakara roop, kartari langlakara. In karmani langlakara arudyata. Arudyata, arudyetam, arudyanta iti bhavati. तत्र ashtadhyayi.com इत्यत्र वयं किञ्चित् सावधानतया पश्यामः चेत् we get to know the forms there itself. एवं यदा संशयाः भवन्ति we can refer to the ashtadhyayi.com. So whenever in between while studying if we get confusion we can refer to the ashtadhyayi.com. सर्वे प्रश्नाः अत्र उत्तरिताः. तर्हि अभ्यासं कुर्मः. यथा अद्य एकवचने बहुवचने एवं अभ्यासाः कृताः अस्माभिः तथा अन्येषां धातूनाम् अभ्यासं स्वयं कुर्वन्तु. शब्दरूपाणि धातुरूपाणि एवमेव श्लोकानां कण्ठस्थीकरणम् अपि कुर्वन्तः भवन्तु. प्रतिदिनं पारायणं कुर्मः. तेन किं भवति, कदाचित् श्लोके विद्यमानाः डायरेक्ट from the shloka questions can be asked, so that it will be easy to answer, I think. So pariksha ishaye tatra maybe in the next week we will inform. Dhanyavadaha. Ram ram.